दुर्गा सूक्तम्। ॐ जातवेदसे सुनवाम सोममरातीयतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुच्छपृथ्वी बहुला न उर्वी भवातोकाय तनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानो स्माकं भोज्यविता तनूनां पृतनाजितगं सहमानमुग्रमग्निगं भुवेम परमः सदस्तात् स नः परिषदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीढ्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमाय जस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णुरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकैहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।